जय श्री गणेश। अथ तंत्रोक्त देवी सूक्तम। नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृतिभद्रायै नियतां प्रणतां स्मतां। रौद्रायै नमो नित्यायै गौर्ये धात्रे नमो नमः। ज्योत्स्नाय चेन्द्ररूपण्ये सुखायै सतं नमः। कल्याणे प्रणता वृद्धे सिद्धे कुर्मो नमो नमः। नैऋत्ये भूवर्त्वा लक्ष्मे शर्वाण्ये ते नमो नमः। दुर्गायै दुर्गपारायै सारायै सर्वकारिण्ये ख्यातै तथैव कृष्णायै धूम्रायै सतं नमः। अतिसौम्यम् अतिरौद्रायै नतस्तस्ते नमो नमः। नमो जगत्प्रतिष्ठायै देव्ये कृते नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शब्दितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चैतन्याभिधीयते नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु बुद्धिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु निद्रारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शुद्धारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः।
या देवी सर्वभूतेषु दयारूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थितः नमस्तस्यै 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 नमो नमः। इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेश्या भूतेषु तस्य व्याप्तिर्वै नमो नमः। चित्तिरूपेण या कृत् मेदत्वाप्यस्थिता जगत् नमस्तस्यै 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 नमो नमः। स्तूतासूरे पूरभीष्टश्रयता तथा सूरेन्द्रेण दिने सेविता करोतु सानां स्वमेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदा। या साम्प्रत्यच्चौदैत्य तरस्मै विरिचा च सुरैः नमस्ते करोतु सानां स्वमेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदा। या च स्मृता तत्क्षणमेवान्तिना सर्वापदो भक्तिविनम्रमूर्तिः करोतु सानां स्वमेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदः। सर्वबाधा प्रशमनं त्रैलोक्यस्यां किलेश्वरी एवमेव त्वया कार्यं स्मद्वैरीविनाशनं करोतु सानां स्वमेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदा। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तुते करोतु सानां स्वमेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदा। सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रय गुणमयी नारायणी नमोस्तुते करोतु सानां स्वमेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदा। शरणागत दीनार्थ परित्राणपरायणी सर्वस्यादिहरे देवी नारायणी नमोस्तुते करोतु सानां स्वमेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदा। सर्वस्वरूप सर्वेशे सर्वशक्तिः समन्विते भयभ्रस्त्रायिनो देवी दुर्गे देवी नमोस्तुते करोतु सानां स्वमेतुरीश्वरी शुभानि भद्राणि विहन्तु चापदा। नमो भगवती जगदम्ब जगदम्ब जगदम्ब।